नारायणा किल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द अथ श्रीमन्नारायणीये त्रिंशदशकः वामनावतारवर्णनं शक्रेण संयतिहतोऽपि बलिर्महात्मा शुक्रेण जीवितनुक्रतुवर्धितो स्म विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रेऽवशेष तव चक्रमुखादभीतः शक्रेण संयतिहतोऽपि बलिर्महात्मा शुक्रेण जीविततनुक्रतुवर्धितोस्मां विक्रान्तिमान् भयनिलीनसुरां त्रिलोकीं चक्रे चक्रेऽवशेष तव चक्रमुखादभीतः पुत्रार्तिदर्शनवशाद्धतिर्विशन्ना तं काश्यपं निजपतिं शरणं प्रपन्ना त्वत्पूजनं तदुदितं हि पयो व्रथाक्यं सा द्वादशाहमचर त्वयि भक्तिपूर्णा तस्या त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुजवपुस्वयमाविरासीः नम्रां च तामिह भवत्तनयो भवेयं गोप्यमदीक्षणमिति प्रलपन् नयासि त्वं काश्यपे तपसि सन्निधधत्तधानीं प्राप्तोऽसि गर्भमदिथेः प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णवदिव्यरूपम् साद्वादशी श्रवणपुण्यधिने भवन्तं पुण्याश्रम तम विवर्षति पुष्पवर्षैः अर्षाकुले सुरगणे कृततूर्यगोशे बद्वांजलिं जय जयेति नुतः पृथिव्यां त्वं तक्षणे पटुतमं भटुरूपमाधा तावत् प्रजापति मुकैरुपनीयमौञ्जी दण्डाजिनाक्षवलयादिभिरर्च्यमानः दे दीप्यमानवपुरीशकृताग्निकार्यः त्वं प्रास्तिता बलिगृहं प्रकृताश्वमेदं गात्रे न भाविमहिमोचितगौरवं प्राग् व्याभृण्वतेव धरणीं चलयन्नयासीः छत्रं परोष्मतिरणार्तमिबाधानः दंडम च धान बजनेश विवसन नीदा तुम ताम्नर मधो धरतटे हायमेगशा मेदशालम आसे दुषित त्वयि रुचा तवरुध्दने त्रिहि बास्पान कि मेशा दहनोनु सनत कुमारा योगीनु शशंके आनीतमाशु भृगुभिर्मघाभिभूतैः त्वां रम्यरूपमसुरः पुलकावृताङ्गः भक्त्या समेत्य सुकृति परिणिज्य पाधो तत्तो क्रतुभिर्द्विजेषु विश्वासतो नु तदिदं दिदि दितिजोपिलेबे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्वं विभो गुरुपुरालयपालयेताः पालयेताः प्रग्लादवं सजतया क्रतुभिर्द्विजेषु विश्वासतो नु तदिदं दितिजोऽपिलेबे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यं सत्त्वं विभो गुरुपुरालय पालयेताः इति श्रीमन्नारायणीयेत् शं दशकं समाप्तं नारायणा किल गुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसंकीर्तनं गोविन्दा गोविन्द